ॐ नमो भगवते वासुदेवाय। ॐ नमो नारायणाय। श्रीमन्नारायणीयं दशकं 21 श्लोका 10। प्लाक्षे अर्करूपम् अयि शाल्मले इन्दुरूपम्। प्राक्षेऽर्करूपमयि शाल्मल इन्दुरूपम्। प्लाक्षेऽर्करूपमयि शाल्मल इन्दुरूपम्। द्वीपे भजन्ति कुशनामनि वह्निरूपम्। द्वीपे भजन्ति कुशनामनि वह्निरूपम्। द्वीपे भजन्ति कुशनामनि वह्निरूपम्। प्लाक्षेऽर्करूपमयि शाल्मल इन्दुरूपम्। द्वीपे भजन्ति कुशनामनि वह्निरूपम्। प्लाक्षेऽर्करूपमयि शाल्मल इन्दुरूपम्। द्वीपे भजन्ति कुशनामनि वह्निरूपम्। क्रौञ्चे अम्बुरूपम् अथ वायुमयं च शाखे। क्रौञ्चेऽम्बुरूपमथ वायुमयं च शाखे। क्रौञ्चेऽम्बुरूपमथ वायुमयं च शाखे। त्वां ब्रह्मरूपम् अपि पुष्करनाम्नि लोकाः। त्वां ब्रह्मरूपमपि पुष्करनाम्नि लोकाः। त्वां ब्रह्मरूपमपि पुष्करनाम्नि लोकाः। क्रौञ्चेऽम्बुरूपमथ वायुमयं च शाखे। त्वां ब्रह्मरूपमपि पुष्करनाम्नि लोकाः। क्रौञ्चेऽम्बुरूपमथ वायुमयं च शाखे। त्वां ब्रह्मरूपमपि पुष्करनाम्नि लोकाः। प्लाक्षेऽर्करूपमयि शाल्मल इन्दुरूपम्। द्वीपे भजन्ति कुशनामनि वह्निरूपम्। क्रौञ्चेऽम्बुरूपमथ वायुमयं च शाखे। त्वां ब्रह्मरूपमपि पुष्करनाम्नि लोकाः। प्लाक्षेऽर्करूपमयि शाल्मल इन्दुरूपम्। द्वीपे भजन्ति कुशनामनि वह्निरूपम्। क्रौञ्चेऽम्बुरूपमथ वायुमयं च शाखे। त्वां ब्रह्मरूपमपि पुष्करनाम्नि लोकाः। प्लाक्षेऽर्करूपमयि शाल्मल इन्दुरूपम्। द्वीपे भजन्ति कुशनामनि वह्निरूपम्। क्रौञ्चेऽम्बुरूपमथ वायुमयं च शाखे। त्वां ब्रह्मरूपमपि पुष्करनाम्नि लोकाः। प्लाक्षेऽर्करूपमयि शाल्मल इन्दुरूपम्। द्वीपे भजन्ति कुशनामनि वह्निरूपम्। क्रौञ्चेऽम्बुरूपमथ वायुमयं च शाखे। त्वां ब्रह्मरूपमपि पुष्करनाम्नि लोकाः।